अग्निश्च मे घर्मश्च मेर् अग्निश्च मे घर्मश्च मेर् अग्निश्च मे घर्मश्च मेर् कश्च मे सूर्यश्च मे कश्च मे सूर्यश्च मे कश्च मे सूर्यश्च मे प्राणश्च मेश्वमेधश्च मे प्राणश्च मेश्वमेधश्च मे प्राणश्च मेश्वमेधश्च मे पृथिवी च मे दितिश्च मे पृथिवी च मे दितिश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्योश्च मे दितिश्च मे द्योश्च मे दितिश्च मे द्योश्च मे शक्वरीरङ्गुलयो दिशश्च मे शक्वरीरङ्गुलयो दिशश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृक्ष मे यज्ञेन कल्पन्तामृक्ष मे यज्ञेन कल्पन्तामृक्ष मे साम च मे स्तोमश्च मे साम च मे स्तोमश्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे यजुश्च मे दीक्षा च मे यजुश्च मे दीक्षा च मे तपश्च मऋतुश्च मे तपश्च मऋतुश्च मे तपश्च मऋतुश्च मे व्रतं च मे होरात्रयोर् व्रतं च मे होरात्रयोर् व्रतं च मे होरात्रयोर् वृष्ट्या बृहद्रथन्तरे च मे वृष्ट्या बृहद्रथन्तरे च मे वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् यज्ञेन कल्पेताम् यज्ञेन कल्पेताम्